सर्वान् अभिवन्द्य अहमग्रे चलामि। वस्तुतः अहं तं कालं सर्वदा स्मरामि। अर्थात् 30 वर्षेभ्यः प्राग् नाम संहितायाः विचारः अधुना प्रचलति। अधुना यत्र शनिः वर्तते तदानीमपि तत्रैव आसीत्। तदेव खलु तथैव चिन्तनीयम्। प्रतिदिनम् अहं चिन्तनकाले स्वगुरुं स्मरामि। किमर्थं स्मरामि इति प्रथमम् उक्त्वा तदनन्तरम् अग्रे गच्छामि। एते प्रायः शनिवासरे रविवासरे च पाठयन्ति स्म। किमर्थं? यतोहि अन्येषु दिनेषु तत्र अन्ये ये छात्राः वर्तन्ते प्राक्शास्त्रीतः आचार्यपर्यन्तम् पुनः स्पष्टतया उक्तवन्तः सिद्धान्तः एव स्वीकरणीयः। पुनः तत्र कालांशाः मदीयाः न वर्तन्ते। कालस्य निर्धारणं मया न कृतमासीत्। ते साक्षात् छात्रावासम् आगच्छन्ति स्म। एवं कुत्र अस्ति? कदाचित् वस्त्रप्रक्षालने अस्मि, तद् अग्रे कर्तुं शक्नोति, चलतु परिसरम्। एवमासीत् तस्मिन् काले। अयं प्रथमः पक्षः। तदानीं मर्कलकिशोरवत् तत्र सम्बन्धः नासीत्। यथा गुरुशिष्ययोः सम्बन्धः मर्कलकिशोरवत् भवति तथा नासीत्। तत्र मार्जालकिशोरवदेव आसीत्। द्वितीयः पक्षः वर्तते, व्याख्याकारः किं वक्तुमिच्छति इति मा पश्य, स्वबुद्ध्या चिन्तनीयम्। तदेव कार्यं मम साक्षात्कारसमयेपि तेनैव मया कार्यं सम्पादितमासीत्। एकस्याः सरलरेखायाः एकं खण्डम् एकस्मिन् धरातले, अपरं खण्डम् अन्यस्मिन् धरातले भवति वा? अयं मम प्रथमः प्रश्नः आसीत् साक्षात्कारे। एवं तावता 12 वर्षाणि व्यतीतानि। शास्त्री प्रथमवर्षे आचार्यैः तत् पाठितमासीत्। किन्तु तेषाम् एकमेव वचनमासीत्, कदापि व्याख्या दृष्ट्वा तदनन्तरं तत्र न करणीयं। प्रथमं तावत् सूत्रं वा श्लोकं वा दृष्ट्वा स्वबुद्ध्या चिन्तनीयमिति। तदर्थमपि तं मनसि निधाय अहमग्रे गतः। वस्तुतः तस्मिन्नेव काले तत्र शास्त्रस्य यत्किमपि ज्ञानं वर्तते तस्य प्रारम्भस्तावत् तदानीमेव आसीत्। तदनन्तरं यतः अहं पलायितः तस्य कारणान्तराणि वर्तन्ते। हरौरुष्टे गुरुस्त्राता गुरोरुष्टेन कश्चन। मम गुरुः रुष्टः जातः, तदपि अहं जानामि। अधुनापि ते स्मरन्ति अहं यतः पलायितः इति। वस्तुतः तत्र कारणान्तरात्, अर्थात् काश्यां पितृपादानाम् आसीत् काश्यां शास्त्रस्य अध्ययनं करणीयमिति। कथं वा तत्र शास्त्रस्य अध्ययनम् अध्यापनं प्रचलति सः अन्यः विषयः, किन्तु काश्यां पठनीयम्। यतोहि यथा मम पितामहस्य पितृव्यौ तत्र मुरलीधर झा महोदयानां शिष्यौ आस्ताम्। तदर्थं तत्र गन्तव्यमिति तेषां मनसि आसीत् पितृपादानां। तदर्थमहं पलायितः। आचार्यैः एकं पत्रमपि प्रेषितमासीत्। कुलपतयः इच्छन्ति प्रतिमासम् अत्र पृथक्तया वृत्तिं दास्यामः इति वदन्ति, अतः आगच्छति इति इतः पत्रमपि प्राप्तम्। तदनन्तरमपि अहं गतः। अधुना अहं वस्तुतः प्रकरणे आगच्छामि। एते अत्र वर्तन्ते, अहं न जाने कथं वा अत्र तम् अंशं छात्राः स्वीकुर्वन्ति इति। इदं मम विद्यास्थानं वर्तते। श्लोके सूत्रे वा यत्किमपि वर्तते चेत् तद् अस्मान् कः पाठयति इति यदि वयं चलामश्चेत् तत्र न कश्चन गुरुः मिलति। किन्तु एतेषां तदेव एकं वचनमासीत्, स्वबुद्ध्या प्रथमं सः यत्किमपि वदति, व्याख्याकारः यत्किमपि वक्तुमिच्छति तत्सर्वं तदनन्तरकाले एव चिन्तनीयम्। यदि सः वदति एवं चित्रस्य निर्माणं करणीयमिति चेत् तन्न कृत्वा पुनः स्वकीयं तत्र प्रयासः करणीयः। यतोहि गणिते साधने तावत्
बहु आयामाः भवन्ति, बहु पक्षाः भवन्ति। वयं तु तत्रैव आगच्छामः। मार्गान्तरं तु सर्वदा मिलति गणिते। तदेव सूत्रम् अधुनापि अहम् अनुसरामि। यत्र यस्मिन् क्षेत्रे मम गतिर्न भवति, यत्र यस्मिन् क्षेत्रे मम तथा अध्ययनं नास्ति, तथापि अहं कदापि तथा न चिन्तयामि अहं मम गतिर्नास्ति इति। केवलं तेनैव उपदेशेन अहं कृतकृत्यः तस्मिन्नेव मार्गे अधुनापि चलामि। तदर्थमेव तादृशं साहसं करोमि। यत्किमपि नूतनं वर्तते, सम्मुखे वर्तते, तत्र कस्मात् प्रान्तात् प्रमाणपत्रं स्वीकरणीयमिति चिन्ता न करणीया। यदस्माभिः चिन्त्यते तद् वस्तुतः शास्त्रानुरूपं वर्तते अथवा शास्त्रविरुद्धं वर्तते इत्यपि न चिन्तनीयं तत्र। तदानीमेव वयं विवेकस्य प्रयोगे समर्थाः भवामः। एतत् तावत् यतोहि 30 वर्षाणि व्यतीतानि। अधुना अहम् इतः पूर्वं कदापि अत्र नागतः एतादृशकर्मणि। अतः अस्मिन् पर्याये कृष्णेश्वरझा महोदयानां वारं वारं दूरवाणी आसीत्। अहं बहुवारम् उक्तवान् अधुना चिन्तयामि इति। यस्मिन् दिने मया आरक्षणं कृतमासीत् तस्मिन्नेव दिने तत्र एकं पत्रमागतं, विधानसभायाम् उपवेशनमस्ति, तत्रापि गन्तव्यमिति। पुनः तस्मात् पूर्वं जयपुर परिसरं गतः अहं, तत्रापि तथैव आसीत्। अधुना इतः साक्षात् अहं भोपालनगरं गच्छामि। एतत् वक्तव्यस्य अयमाशयः। अयं प्रथमवारम् अहमत्र किमपि वच्मि। तदर्थम् अधुना अवसरः आगतः। सम्मुखे मम गुरवः वर्तन्ते। अत्र गुरूणां सम्मुखे कथं वक्तव्यमिति चिन्तामहं न करोमि, यतोहि सा प्रेरणा तु तैरेव प्राप्ता। अग्रे गच्छामः संहितायाः विषये। साहित्ये व्याख्या भवति, अन्यत्र च कामेण्टरी। वयं बहु क्षेत्रस्थान् विषयान्